नमस्कार, कश्मीरी पंडित कल्चर में मैं उज्ज्वल हांडू आपका स्वागत करती हूँ। जैसा कि आप सभी जानते ही हैं कि हमारी सभी प्रकार की पूजा में, चाहे वह त्योहारों पर करी जाने वाली पूजा हो, जन्मदिन की पूजा हो या विवाह कहान्यत्र जैसे संस्कारों पर करी जाने वाली पूजा हो, हम प्रेपुन मंत्रों द्वारा देवताओं को नैवेद्य अर्पण करते हैं। प्रेपुन क्या है, ये क्यों किया जाता है और इसमें हम क्या पढ़ रहे हैं, इस पर मैंने पहले भी एक वीडियो बनाया है, आप चाहें तो उसे भी देख सकते हैं। पूरे साल में हम कई बार प्रेपुन मंत्रों को पढ़ते हैं, इसीलिए घरों में अधिकतर लोग इसे अच्छे से पढ़ सकते हैं। लेकिन कुछ लोग जो संस्कृत से अच्छे से परिचित नहीं हैं, उन्हें प्रेपुन मंत्र पढ़ने में थोड़ी कठिनाई का अनुभव होता है। कभी किसी कारण पंचांग उपलब्ध ना हो और प्रेपुन करना पड़े तो भी मुश्किल हो जाती है। इसी समस्या का हल करने के लिए मैं आज के इस वीडियो में लेकर आई हूँ प्रेपुन मंत्र। प्रेपुन पढ़ने से पहले हमें कुछ बातों की जानकारी होनी चाहिए, जैसे ऋतुपति नारायण का नाम। प्रत्येक मास के लिए अलग-अलग ऋतुपति का नाम पढ़ा जाता है, जो कि जंत्री में दिए गए हैं। जिस महीने में हम प्रेपुन करते हैं उसी मास के ऋतुपति नारायण का नाम पढ़ना चाहिए। नीचे डिस्क्रिप्शन बॉक्स में भी सभी महीनों के ऋतुपति नारायण के नाम दिए गए हैं। दूसरा, हमारे भैरव का नाम। प्रेपुन मंत्रों में जहां आनंदेश्वर भैरवाय लिखा गया है, वहां पर हमें अपने कुल के भैरव का नाम बोलना चाहिए। तीसरी बात है अपने इष्ट देवी का नाम। जहां पर लिखा है कि अपने इष्ट देवता का ध्यान करते हुए पढ़ें, वहां आप अपनी इष्ट देवी का नाम पढ़ें। और चौथी बात है प्रेपुन के दिन का महीना, पक्ष और तिथि, जो कि हिंदू पंचांग के अनुसार होती है। इसके अलावा पूजा के समय दाहिने हाथ की अनामिका यानी रिंग फिंगर में कुशा से बनी हुई पवित्री पहननी चाहिए। अगर वो नहीं है तो सोने की अंगूठी पहनी होनी चाहिए। तो अब हमें इन सब की जानकारी हो गई। अब हम प्रेपुन करेंगे और उसके लिए हमें एक थाली में नैवेद्य और एक प्लेट में सूट क्षेत्रपाल और इसके अलावा अर्घ, पुष्प, तिलक, जल आदि तैयार रखने। तो चलिए प्रेपुन मंत्र पढ़ते हैं। अमृतेश मुद्रया अमृतीकृत्य अमृतम अस्तु अमृतायताम नैवेद्यम सावित्राणि सावित्रस्य देवस्य त्वा सवितो प्रस्वे अश्विनोर्बाहुभ्याम पूषणो हस्ताभ्याम आददे महागणपते कुमाराय श्रेये सरस्वते लक्ष्मे विश्वकर्मणे द्वार देवताभ्य प्रजापते ब्राह्मणे कलश देवताभ्य ब्रह्मा विष्णु महेश्वर देवताभ्य चातुर्वेदेश्वराय सानुचराय ऋतुपते नारायणाय दुर्गाय त्र्यंबकाय वरुणाय यज्ञपुरुषाय अग्निश्वातादिभ्यः पितृगण देवताभ्यः ओम भगवते वासुदेवाय संकर्षणाय प्रद्युम्नाय अनिरुद्धाय सत्याय पुरुषाय अच्युताय माधवाय गोविंदाय सहस्रनामने विष्णवे लक्ष्मी सहिताय नारायणाय भगवते भवाय देवाय शर्वाय देवाय रुद्राय देवाय पशुपते देवाय उग्राय देवाय भीमाय देवाय महादेवाय ईशानाय देवाय ईश्वराय देवाय महादेवाय पार्वती सहिताय परमेश्वराय विनायकाय एकदंताय कृष्णपिंगलाय गजाननाय लंबोदराय भालचंद्राय हेरंबाय आखुर्थाय विघ्नेशाय विघ्नभक्षाय वल्लभा सहिताय श्री महागणेशाय भगवते क्लीं काम कुमाराय षण्मुखाय मयूरवाहनाय पार्वती नंदनाय सेनाधिपतये कुमाराय भगवते ह्रां ह्रीं सह सूर्याय सप्तश्वाय अनश्वाय एकश्वाय नीलश्वाय प्रत्यक्ष देवाय तेजोरूपाय परमार्थसाराय प्रभासहिताय आदित्याय भगवते आमाय कामाय चारवंगे टंकधारणे ताराय पार्वतीय यक्षिणे श्री शारिका भगवती श्री शारदा भगवती श्री महारागी भगवती श्री ज्वाला भगवती व्रीड़ा भगवती वैखरी भगवती वितस्ता भगवती गंगा भगवती यमुना भगवती सिद्ध लक्ष्मी महालक्ष्मी महात्रिपुर सौंदर्य सहस्रनामे देवै भवानी अभयंकरी देवै भवानी क्षेमकरी भगवती सर्वशत्रुघातिने एह राष्ट्राधिपतये आनंदेश्वर भैरवाय इंद्राय वज्रहस्ताय अग्नेय शक्तिहस्ताय यमाय दंडहस्ताय नैऋत्ये खड़गहस्ताय वरुणाय पाशहस्ताय वायवे ध्वजहस्ताय कुबेराय गदाहस्ताय ईशानाय त्रिशूलहस्ताय। ब्राह्मणे पद्महस्ताय, विष्णवे चक्रहस्ताय, अनंतादिभ्यो अष्टाभ्य कुलनाग देवताभ्य, अगन्या आदित्याभ्याम, वरुण चंद्रमोभ्याम, कुमार भौमाभ्याम, विष्णु बुधाभ्याम, इंद्रा बृहस्पतिभ्याम, सरस्वती शुक्राभ्याम, प्रजापति शनिश्चराभ्याम, गणपति राहुभ्याम, रुद्रकेतुभ्याम, ब्रह्मा ध्रुवाभ्याम, अनंता अगस्ताभ्याम, ब्राह्मणे कूर्माय ध्रुवाय अनंताय हरिये लक्ष्मी कमलाय शिख्यादिभ्य 45 वास्तुष्पति याग देवताभ्य, ब्रह्मादिभ्यो मातृभ्य, गौरीदिभ्यो मातृभ्य, ललितादिभ्यो मातृभ्य, दुर्गा क्षेत्र गणेश्वर देवताभ्य, राका देवताभ्य, त्रिका देवताभ्य, शनिवाली देवताभ्य, यामी देवताभ्य, रौद्री देवताभ्य, ऐन्द्री देवताभ्य, वारुणी देवताभ्य, बारस्पति देवताभ्य, ओम भूर देवताभ्य, ओम भुव देवताभ्य, ओम स्व देवताभ्य, ओम भूर्भुव स्व देवताभ्य, अखंड ब्रह्मांड याग देवताभ्य, धूर्भ्य उपधूर्भ्य महागायत्री सावित्री सरस्वती हिरकादिभ्यो वटकादिभ्यो उत्पन्नम अमृतम दिव्यम प्राक क्षीरो दधि मंथनात् अनम अमृतम रूपेण नैवेद्यम प्रतिगृहताम। अपने इष्ट देवता का ध्यान करते हुए पढ़ें। बोलो शारिका भगवती की जय। ओम तत्सद ब्रह्म अद्यतावत तिथौ। अद्य आज का मास पक्ष और तिथि बोले। अद्य अमुक मासस्य अमुक पक्षस्य अमुक तिथौ आत्मनो वांगमन कायोपार्जित पाप निवारणार्थम ओम नमो नैवेद्यम निवेदयामि नमः। अब सुटू की पूजा करनी है। सुटू का स्पर्श करते हुए पढ़े। याकाचित योगिनी रौद्रा सौम्या घोरतरा परा खेचरी भूचरी रमा तुष्टा भवन्तु में सदा। सुटू को अंगूठे से तिलक लगाकर अर्घ फूल डालते हुए पढ़े। आकाश मातृभ्यो अनम नमः, आकाश मातृभ्यो समालभनम गंधो नमः, अर्घो नमः पुष्पम नमः। सुट्टू के 7 मिर्चियाँ अथवा 7 छोटे प्रसाद के भाग रखे हुए होते हैं। पहली मिर्ची को स्पर्श करते हुए पढ़े। भगवते वासुदेवाय अनम शीरम मोदकादीन समर्पयामि नमः। दूसरी को स्पर्श करते हुए पढ़े। भगवते भवाय देवाय अनम समर्पयामि नमः। तीसरी को स्पर्श करते हुए पढ़ें। भगवते विनायकाय अनम समर्पयामि नमः। चौथी को स्पर्श करते हुए पढ़ें। ह्राम ह्रीम सूर्याय अनम समर्पयामि नमः। पांचवी को स्पर्श करते हुए पढ़ें। इष्ट देवी भगवते अनम मोदकान मिष्टानम क्षीरम समर्पयामि नमः। अंतिम 2 भागों या 2 मिर्चियों पर अर्घ पानी डालते हुए पढ़ें। यस्मिन् निवसते क्षेत्रे क्षेत्रपाला संकिंकरः तस्मै निवेद्यम अद्य बलिम पानी सुयंतम श्याम क्षेत्राधिपते अनम नमः, राम राष्ट्राधिपते अनम नमः, सर्वाभय वर प्रदो मयि पुष्टि पुष्टिपति दधातु। दोनों हाथों में फूल लेते हुए प्रणाम करते हुए पढ़ें। आपन्नो अस्मि शरण्यो अस्मि सर्वस्थासु सर्वदा भगवन् त्वां प्रपन्नो अस्मि रक्ष मां शरणागतम्। उभाभ्यां जानुभ्यां पाणिभ्यां शिरसा वचसा चोरसा मनसा च नमस्कारं करोमि नमः। अब हमें देवताओं का तर्पण करना है, जो कि इसका ध्यान रखना है, हमें हाथों के आगे वाले भाग से पानी नीचे गिराना है। सीधा हाथ रखते हुए पढ़े। नमो ब्राह्मणे नमो अस्त्वग्ने नमः पृथ्वे नमः औषधिभ्य नमो वाचे नमो वाचस्पते नमो विष्णवे बृहते कृणोमि इत्येतासाम् एव देवतानां सारिष्ठिं सायुज्यं सलोकतां सामीप्यम् आपनोति य एवं विद्वान स्वाध्यायम् अधीते। आज्ञा मांगते हुए पढ़ें। आज्ञा में दीयताम नाथ नैवेद्यस्य अस्य भक्षणे शरीर यात्रा सिद्ध्यर्थम भगवान शंतुम अर्हसि। पुष्प चढ़ाते हुए पढ़ें। आपन्नो अस्मि शरण्यो अस्मि सर्वस्थासु सर्वदा भगवत्वाम प्रपन्नो अस्मि रक्ष माम शरणागतम। अब ये पूजा समाप्त हो गई। प्रेपुन की पूजा, जो हाथ में पवित्री पहना है वो निकाल दीजिए, और जो चोटू की पूजा हमने करी है उसे बाहर घर की बाहर मुंडेर पर रख देते हैं, और अब प्रसाद को खा सकते हैं। तो इसी के साथ हमारी ये प्रेपुन की पूजा समाप्त हुई। आपको मेरा ये वीडियो कैसा लगा, आशा करती हूँ आपको पसंद आया होगा। आप इसे प्लीज़ लाइक और शेयर करें और मेरे चैनल को सब्सक्राइब करें। बेल आइकन दबाना ना भूलें। एक नए वीडियो के साथ जल्द ही आपसे दोबारा मिलती हूँ। तब तक के लिए नमस्कार।